नमस्ते मित्राणि। अद्य लघुचलनचित्रस्य पञ्चमदिनं वर्तते। वयम् अत्र वने आगताः स्मः। अद्य तु अस्माकं कृते नदीतीरे गन्तव्यम् अस्ति। नदीतीरस्य अद्य एकं सीन् स्वीकर्तव्यमस्ति। अतः अद्य वयं नदीतीरे गच्छन्तः स्मः। सर्वे अस्माकं पात्रधारिणः तत्र पृष्ठे वर्तन्ते। तत्र द्रष्टुं शक्नुवन्ति भवन्तः। आगच्छन्ति तेपि। एकः गतवान् अस्ति किञ्चित् तस्य वस्त्रं परिवर्तनं कर्तुं। सोऽपि आयाति इदानीं क्षणे एव। पुनः इतः गन्तव्यम् इदानीं। मित्राणि, इदानीं दर्शयामि, आगच्छन्तु। नदीतीरे अस्माकम् अद्यतन शूट् वर्तते, कथम् अस्ति इति। पुनः अत्र एकः शिवलिङ्गः अपि वर्तते, तदपि दर्शयामि। अत्र शिवलिङ्गः वर्तते अत्र। पुनः इदमेव अस्माकं नदीतीरम्। अत्र तुङ्गातटे वयं स्मः। अद्य तुङ्गातटे अत्रैव अद्यतन शूट् वर्तते अस्माकम्। अत्र शिवलिङ्गाय नमस्कारं कुर्वन्तु सर्वे। इदं बहु प्राचीनशिवलिङ्गः इति कथयन्ति जनाः। मित्राणि, पश्यन्तु, अद्यतन शूट् अस्माकम् अत्रैव नदीतीरे वर्तते। सर्वे समागताः स्मः। अत्र गच्छन्तः सन्ति। अद्यतन शूट् अत्रैव वर्तते इति कृत्वा। पुनः पश्यन्तु, अत्र एवमस्ति अस्माकम् अद्यतन शूट् स्थानं। पुनः मिलामः। राम राम मित्राणि। राम राम मित्राणि। पश्यन्तु, अत्र कियत् शान्तिः वर्तते।